हरिः ओम् नमः सर्वेभ्यः। भाषापाकः द्वितीयः इत्यस्य अद्य 17 पाठः। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। णिजन्तप्रकरणस्य अध्ययनं प्रचलत् अस्ति। तत्र पूर्वस्मिन् पाठे अस्माभिः णिजन्तप्रक्रियायाः केचन अंशाः आदौ अधीताः। तत्र मुख्यरूपेण कः विषयः अंशः स्मर्तव्यः इति चेत् केषाञ्चन धातूनां विषये घटादयः मितः इति गणसूत्रेण नो चेत् अन्यैः कैश्चन गणसूत्रैः मित्त्वं विधीयते। मित्त्वस्य प्रयोजनं किमिति चेत् प्रक्रियायां मितां ह्रस्वः इत्यनेन उपधाह्रस्वः भवति। अस्मिन्नेव सन्दर्भे अद्य अपि बहूनि उदाहरणानि पश्यामः। तदनन्तरं पूर्वस्मिन् वर्गे णिजन्तधातूनां कर्तरिवाक्येषु कथं प्रयोगः भवति तद्दृष्टं। तत्र गतिबुद्धिप्रत्यवसानार्थशब्दकर्मा कर्मकाणाम् अणिकर्तासणौ हृक्रोरन्यतरस्याम् इति द्वे सूत्रे कानिचन वार्तिकानि दृष्टानि। एतैः सर्वैः येषां निर्देशः कृतः अस्ति तेषां धातूनां विषये शुद्धकर्तुः ण्यन्तप्रयोगे कर्मसंज्ञा भवति। अतः द्वितीया विभक्तिः प्रयुज्यते, यथा पिता पुत्रं ग्रामं गमयति इति। अन्येषां धातूनां विषये शुद्धकर्तुः कर्तृसंज्ञा एव तिष्ठति, अतः तस्य तृतीया विभक्तिः भवति पिता पुत्रेण पत्रं लेखयति इति। एतत् सर्वं दृष्ट्वा तदनन्तरं ण्यन्तानां कर्मणि प्रयोगे कीदृशं परिवर्तनं भवति तस्य त्रयः पद्धतयः दृष्टाः। तत्र कारिका अपि अस्माभिः एका अधीता। बुद्धिभक्षार्थयोः शब्दकर्मणां च निजेच्छया प्रयोज्यकर्मण्यन्येषां ण्यन्तानां लादयो मताः इति कारिकां दृष्ट्वा तस्य भिन्नानि उदाहरणानि दृष्टानि। अद्य इदानीम् अग्रे सरामः। णिजन्तप्रकरणे अस्मात् अग्रे भवतां पुस्तके विद्यमानाः सर्वेऽपि पाठाः बहु सरलाः सन्ति। एतेषु सर्वेषु पाठेषु भिन्नानां धातूनां ग्रहणं कृत्वा स्मृ इति अस्ति, घट अस्ति, भी अस्ति, ज्वल अस्ति, ज्ञा अस्ति, श्रम अस्ति इत्येतेषां षण्णां धातूनां ग्रहणं कृत्वा एतेषां विषये णिजन्तप्रयोगः कथं सिद्ध्यति, तस्य कानि उदाहरणानि साहित्ये विद्यन्ते, केषाञ्चन प्रयोगाणां विषये सिद्धौ कश्चन दोषः विधीयते वा, तस्य निराकरणं कथं करणीयम्, एते सर्वे विषयाः अत्र चर्चिताः वर्तन्ते। सर्वेपि लेखाः सरलाः सन्ति। सर्वेषामपि अध्ययनम् अद्यतनैव वर्गे कर्तुं शक्यं। प्रारभामहे। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 49अधिकशततमः 60अधिकशततमः च पाठः। एतयोः मिलित्वा अध्ययनं कुर्मः। एतयोः मध्ये स्मृ इति धातोः विषये अस्मात् धातोः णिच् प्रत्ययः कथं भवितुम् अर्हति अस्मिन् विषये किञ्चित् चिन्तनं कृतमस्ति। तत्र धातुपाठे पश्यामश्चेत् धातुपाठे स्मृ इत्याख्यौ द्वौ धातु दृश्येते। उभौ अपि भ्वादिगणे एव स्तः। स्मृ आध्याने इति धातुः, स्मृ चिन्तायाम् इति अपरः। अतः तत्र धातुपाठे स्मृ इति द्वौ धातु, चिन्तायाम् इत्यस्य विषये किञ्चित् ऊहः अत्र आदौ भवति। स्मृ चिन्तायाम् इति प्रथमः धातुः। चिन्तायाम् इत्युक्ते to bring to memory, to remember. In the normal sense, whatever is the meaning of the smru dhatu that we know, सः स्मृ चिन्तायाम् इति धातुः अस्ति। स्मृति पथं प्रति आनयनम् इति तस्य अर्थः। अयं धातुः सकर्मकः अस्ति। You can see in the dhatu पाठ both of these are सकर्मक. So अयं धातुः सकर्मकः अस्ति। अतः यस्य स्मरणं भवति तस्य कर्मसंज्ञा विधीयते। हनुमान् रामं स्मरति इति उदाहरणम्। अस्मात् धातोः णिच् प्रत्ययः यदा क्रियते तदा स्मृ इत्यस्य वृद्धिं कृत्वा आर् इति भवति। स्मारी इति आतिदेशिकधातुः सिद्ध्यति।
हनुमान् स्मारयति इति तत्र णिजन्तः प्रयोगः। इदानीम् अत्र स्मारयति इति शब्दस्य वाक्ये यदा प्रयोगः भवति तदा मूलवाक्यस्य यः शुद्धकर्ता, यथा रामः स्मरति नो चेत् सीता स्मरति इत्यस्मिन् वाक्ये सीता इति शुद्धकर्ता, अस्य कर्तृपदस्य णिजन्तप्रयोगे कीदृशं परिवर्तनं भवति? तत्र कर्तृपदेन कर्तृसंज्ञां त्यक्त्वा कर्मसंज्ञायाः ग्रहणं क्रियते वा इति किञ्चित् चिन्तनं कुर्मः। तत्र यदि णिजन्तप्रयोगे शुद्धकर्तुः कर्मसंज्ञा भवेत् तर्हि हनुमान् सीतां स्मारयति इति साधुप्रयोगः। यदि णिजन्तप्रयोगे शुद्धकर्तुः कर्मसंज्ञा न भवेत् तर्हि हनुमान् सीतया स्मारयति इति प्रयोगः। इदानीमत्र किञ्चित् चिन्तनं। स्मृ इति धातुः बुद्ध्यर्थकः अस्ति। When you say we are memorizing, you are bringing something into your brain. अतः गति बुद्धि प्रत्यवसानार्थ इत्यस्मिन् सूत्रे बुद्धिः इति शब्दः वर्तते। तस्य आधारेण तस्य सामर्थ्येन अत्र शुद्धकर्तुः अवश्यं कर्मसंज्ञा भवितुमर्हति। यथा गति इत्यस्य विषये पिता पुत्रं ग्रामं गमयति, तत्र कर्मसंज्ञा कृता अस्ति, तथैव स्मृधातोः विषये अपि शुद्धकर्तुः प्रामुख्येन कर्मसंज्ञा एव भवितुम् अर्हति। परन्तु प्रयोगे तादृशं न दृश्यते। स्मृचिन्तायाम् इत्यस्य प्रयोगे शुद्धकर्तुः कर्मसंज्ञा नैव कृता दृश्यते। तस्य स्पष्टीकरणं तत्र सिद्धान्तकौमुद्यां किं दत्तमस्ति? गतिबुद्धिप्रत्यवसानार्थ इत्यत्र विद्यमानेन बुद्धि इति शब्देन ज्ञानसामान्यस्यैव ग्रहणं भवति। General method of acquiring knowledge is classified or categorized or included under the term buddhi. बुद्धि इति शब्देन गतिबुद्धिप्रत्यवसानार्थ इत्यस्मिन् सूत्रे बुद्धि इति शब्देन केवलं ज्ञानसामान्यार्थानामेव ग्रहणं, तद् विशेषार्थानां specific type of input, like input through the memory or input through say smelling, specific type of input is not included. So ज्ञान सामान्यार्थानामेव ग्रहणं, तद् विशेषार्थानां ग्रहणं नास्ति। अतः स्मरति जिघ्रति तत्रापि बुद्धेः सम्बन्धः अस्ति, परन्तु तद् ज्ञानसामान्यं न ज्ञानविशेषः। अतः तस्य विषये गतिबुद्धिप्रत्यवसानार्थ सूत्रस्य प्रयोगः न भवति। अतः तत्र शुद्धकर्तुः ण्यन्तप्रयोगे कर्तृसंज्ञा एव। अतः तत्र तृतीया विभक्त्या प्रयोगः स्मारयति देवदत्तेन, घ्रापयति देवदत्तेन, एतादृशाः प्रयोगाः तत्र भवितुमर्हन्ति। अतः स्मृचिन्तायाम् इति धातोः णिजन्तप्रयोगे शुद्धकर्तुः तृतीयया एव निर्देशः क्रियते। हनुमान् सीतया रामं स्मारयति इति साधुप्रयोगः, सीता रामं स्मरति इति शुद्धः प्रयोगः। णिजन्तप्रयोगः तु हनुमान् सीतया रामं स्मारयति, हनुमान् सीतां रामं स्मारयति इति असाधुप्रयोगः। अनेनैव प्रकारेण पिता पुत्रेण धर्मं स्मारयति इति वक्तव्यं, पिता पुत्रं धर्मं स्मारयति इति न वक्तव्यम्। परन्तु कुत्रचित्, in some rare cases, कुत्रचित् स्मृधातोः स्मारयति इति यदा प्रयोगः भवति तदा शुद्धकर्तुः कर्मत्वं स्वीकृतं दृश्यते, शुद्धकर्तुः द्वितीया प्रयुक्ता दृश्यते। यथा मुद्राराक्षसे प्रयोगः अस्ति, न खलु चन्द्रगुप्तदोषाः अतिक्रान्तपार्थिवगुणान् अधुनां स्मारयन्ति प्रकृतिः। तत्र प्रकृति इति शुद्धकर्ता, तत्र णिजन्तप्रयोगे तस्य द्वितीया बहुवचनम् इत्युक्ते कर्मसंज्ञा कृता दृश्यते। अतः अस्मिन् वाक्ये प्रकृति इति शुद्धकर्तुः णिजन्तप्रयोगे द्वितीयान्तः पाठः दृश्यते। अस्य समाधानं कथं करणीयम् इति चेत् कथञ्चित् करणीयं। बेसिकली वी हैव टू फाइंड अ वे आउट, स्थितस्य गतिः चिन्तनीया। अतः अत्र एतेषु सन्दर्भेषु
स्मृ चिन्तायाम् इत्यस्य बुद्धिसामान्यत्वं स्वीक्रियते. So earlier when we did not want the karma samnya, we say buddhi vishesha. Now we want the karma samnya, so we say buddhi samanya. So it is all dicey game. परंतु तत्र स्थितस्य गतिः चिन्तनीया इति न्यायेन यत्र एतादृशाः प्रयोगाः दृश्यन्ते तेषां विषये एव स्मृ चिन्तायाम् इत्यस्य बुद्धि सामान्यत्वं स्वीक्रियते. As soon as you get a buddhi samanya gati buddhi pratyavasarartha iti सूत्रस्य तत्र प्रयोगः संभवति, अतः तत्र शुद्धकर्तुः कर्मत्वं भवितुम् अर्हति. अतः अत्र मुद्राराक्षसस्य डुण्डिराजव्याख्याने अयमेव विषयः तत्र स्पष्टीकृतः अस्ति. स्मरतिः ज्ञानसामान्यवचनः, अतः गतिबुद्धित्यनेनैव कर्मत्वं. यद्वा इत्युक्ते नो चेत् प्रकृतिभिः इति पाठः साधु. अतः तत्र तेन द्वितीया पद्धति इत्युक्ते अल्टर्नेटिव् अपि दत्तः अस्ति. अत्र अधुना स्मारयन्ति प्रकृतिः इत्यस्य स्थाने अधुना स्मारयन्ति प्रकृतिभिः इति तृतीयान्तः प्रयोगः अपि साधुत्वं प्राप्नोति. तृतीयान्तः प्रयोगः क्रियते चेत् तत्र स्मृ धातोः विषये बुद्धिविशेषः स्वीकृतः अस्ति इति वक्तुं शक्यते. अतः यत्र यत्र स्मृ चिन्तायाम् इति धातोः विषये बुद्धिसामान्यत्वं स्वीक्रियते तत्र कर्मत्वेन प्रयोगः, यत्र स्मृ चिन्तायाम् इति धातोः विषये बुद्धिविशेषत्वं स्वीक्रियते तत्र कर्तृत्वेन प्रयोगः. परन्तु एतत् सर्वं शिष्टप्रयोगानां विषये एव. अस्माभिः तु तृतीयया एव प्रयोगः करणीयः. अतः शिष्टप्रयोगान् विहाय अन्येषु स्थलेषु स्मारयति इत्यस्य प्रयोगे शुद्धकर्तुः कर्मत्वं नैव भवति. अतः त्वं मां स्मारय, वेरी कॉमनली यूज प्रयोग. त्वं मां स्मारय एतादृशः प्रयोगः अनुचितः, अस्माभिः न प्रयोक्तव्यः. पंडितैः नो चेत् काव्येषु प्रयुक्तः अस्ति चेत् तस्य कथञ्चित् समाधानं वक्तव्यं, परन्तु अस्माभिः अयं प्रयोगः न कर्तव्यः. त्वं मया स्मारय इत्येव प्रयोगः अत्र साधुत्वं प्राप्नोति. एतत् सर्वं विवेचनं स्मृ चिन्तायाम् इति धातोः विषये अस्ति. धातुपाठे स्मृ इत्याख्यौ द्वौ धातु. इदानीं द्वितीयस्य धातोः विषये स्मृ आध्याने इत्यस्य विषये पश्यामः. तत्र स्मृ आध्याने इति द्वितीयः धातुः. कः अर्थः? डीप रिमेम्बरेन्स. Typically remember somebody with sorrow or pain. Utkantha purvaka ichha iti artha. So the general act of remembering, like you remember a lesson, you remember some sentence, you remember a person, and so on, is the previous dhatu smru chintayam. This is an emotional remembrance, typically with sorrow or pain. So a negative kind of emotion is attached to it. स्मृ आध्याने इति सः धातुः. अयमपि सकर्मकः धातुः. यस्य स्मरणं क्रियते तस्य कर्मसंज्ञा भवति. सः प्रियां स्मरति. अत्र अस्मिन् सन्दर्भे maybe there is a separation, so there is a deep remembrance with sorrow, pain, something like that. इदानीम् अस्य धातोः विषये कः विशेषः? किमर्थं धातुपाठे एतादृशं धातुद्वयमुक्तं? He could have just said स्मृ आध्याने चिन्तायां च. He could have created one dhatu. So स्मृ आध्याने इति पृथक् रूपेण धातुः किमर्थम् उक्तः इति चेत् अयं स्मृ आध्याने इति धातुः घटादिगणे स्वीक्रियते. अतः स्मृ चिन्तायाम् इति धातुः घटादिगणे नास्ति. स्मृ आध्याने इति धातुः घटादिगणे वर्तते. अतः घटादयः मितः इत्यनेन अयं मित् भवति. अतः णिच् प्रत्यये परे मितां ह्रस्व इत्यनेन उपधारस्वे कृते स्मरयति इति रूपं सिद्ध्यति. अतः अत्र स्मृ आध्याने इत्यस्य स्मरयति इति रूपं, स्मृ चिन्तायां पूर्वं दृष्टः तस्य स्मारयति इति रूपम् इति रूपेषु भेदः विद्यते. वाक्ये प्रयोगेषु भेदः अस्ति वा? तर्हि अत्रापि स्मृ आध्याने इत्यस्य विषये अपि ज्ञानसामान्यत्वं स्वीकर्तव्यं, ज्ञानविशेषत्वं वा स्वीकर्तव्यम् इति कश्चन तत्र प्रश्नः उदेति. तत्र अस्य धातोः विषये स्मृ आध्याने इत्यस्य विषये ज्ञानसामान्यत्वं स्वीकृत्य
कर्तृपदस्य इत्युक्ते शुद्धकर्तुः अवश्यं ण्यन्तप्रयोगे कर्मसंज्ञा भवति। तत् कथमिति चेत्, तत् किमर्थमिति चेत् भाष्यकारेण णेरणो यत् कर्मणो चेत् स कर्ता अनाध्याने इत्यस्मिन् सूत्रे, अस्य सूत्रस्य भाष्ये अस्य धातोः स्वयमेव तादृशः प्रयोगः कृतः अस्ति। स्मरयति एनं वनगुल्मः स्वयमेव इति अत्र प्रयोगः दृश्यते। स्मरयति एनं वनगुल्मः स्वयमेव इत्यस्य प्रयोगस्य सामर्थ्यात् स्मृ आध्याने इति धातोः विषये ण्यन्तप्रयोगे शुद्धकर्तृपदस्य कर्मत्वं विधीयते। So understand this point. स्मृ चिन्तायाम् इति धातुः तत्र स्मारयति इति रूपं, तस्य विषये कर्तृपदस्य तृतीया प्रयोक्तव्या। स्मृ आध्याने इति धातुः तस्य विषये स्मरयति इति रूपं, तस्य अनुषंगेन कर्तृपदस्य कर्मसंज्ञा भवति, अतः तत्र द्वितीया विभक्तिः प्रयोक्तव्या। अतएव किरातार्जुनीये तद्वचनं तं प्रियां स्मरयति, सो तं प्रियां स्मरयति. So vachana is the nijanta karta, tam saha is the shuddha karta, tasya atra dvitiyaya कर्मत्वेन प्रयोगः कृतः अस्ति। तद्वचनं तं प्रियां स्मरयति, एतादृशाः प्रयोगाः अनेनैव नियमेन साधुत्वं प्राप्नुवन्ति। अस्मिन् सन्दर्भे, so what we looked so far, स्मृ चिन्तायाम् इत्यस्य स्मारयति तत्र कर्तृपदस्य तृतीया, स्मृ आध्याने इत्यस्य स्मरयति तत्र कर्तृपदस्य द्वितीया। कर्तृपदस्य इत्युक्ते शुद्ध धातोः कर्तृपदस्य, so that is obvious, I won't be speaking that again and again. अस्मिन्नेव सन्दर्भे व्याख्यानेषु कथम् अयं विषयः उपस्थापितः अस्ति तत् पश्यामः। तत्र गतिबुद्धि प्रत्यवसानार्थ इत्यस्मिन् सूत्रे सिद्धांत कौमुद्यां किमुच्यते. So in this sutram Siddhanta Kaumudi, this is the sentence that we saw a few minutes ago. In this sutram Siddhanta Kaumudi is justifying the buddhi samanyatva versus buddhi visheshatva, and it is attributing buddhi visheshatva to smrut chintayam. So smrut chintayam iti dhatoh विषये बुद्धि विशेषः, अतः तत्र तृतीया एव इति विषयः अत्र ज्ञापितः अस्ति। सूत्रे इत्युक्ते गतिबुद्धि इत्यस्मिन् सूत्रे ज्ञानसामान्यार्थानामेव ग्रहणं तद् विशेषार्थानां न, अतः स्मरति जिघ्रति इत्येतेषां विषये तृतीया एव भवति, कर्मसंज्ञा न भवति। स्मारयति देवदत्तेन, घ्रापयति देवदत्तेन इति प्रयोगाः अत्र संगच्छन्ते। एतत् पूर्वमेव दृष्टम्। अस्मिन् सन्दर्भे अस्मिन्नेव सूत्रे प्रौढमनोरमायां किमुच्यते, तत्र द्वितीयस्य स्मृ धातोः स्मृ आध्याने इत्यस्य तत्र निर्देशः क्रियते। णेरणौ इति सूत्रे वनगुल्मः स्वयमेव इति उदाहरणं यद् दत्तमस्ति तद् स्मृ आध्याने इति धातोः उदाहरणं, तत्र भाष्यप्रयोगात् कर्मत्वं बोध्यम् इति अत्र आशयः। अतः स्मृ चिन्तायाम् इत्यत्र तादृशः भाष्यप्रयोगः नास्ति, स्मृ आध्याने इत्यस्य विषये तादृशः भाष्यप्रयोगः अस्ति। तत्र रूपे अपि भेदः। स्मृ चिन्तायाम् इत्यत्र स्मारयति इति भवति, स्मृ आध्याने इत्यत्र स्मरयति इति भवति। तत्रैव प्रौढमनोरमायाम् अग्रे किमुच्यते, सः एव विषयः इतोपि स्पष्टीकृतः अस्ति। आध्यायनार्थकः इत्युक्ते आध्यानि इति धातुः सः घटादौ विद्यते, तद् भिन्नः। So keeping the smru adhyane dhatu aside, which means we are talking about smru chintayam. So adhyayanarthaka ghatadi bhinna smaratehe yoge tad bhashya pramanya karmatva abhavaha. स्मृ चिन्तायाम् इत्यस्य विषये शुद्ध धातोः कर्मत्वं, शुद्ध धातोः कर्तुः कर्मत्वं न भवति, शुद्ध कर्तुः कर्मत्वं न भवति। घटादेः इत्युक्ते घटादि गणे विद्यमानः स्मृ आभ्याने इति धातुः, तस्य विषये तु कर्मत्वं भवति एव इति सर्वम् अत्र प्रौढमनोरमायां सिद्धान्तकौमुद्यां च विवृतम् अस्ति। Now something very interesting is being mentioned in your book ahead.
तत्र तत्त्वबोधिन्यां गतिबुद्धिप्रत्यवसानार्थ इत्यस्मिन् सूत्रे मुद्रणदोषः कश्चन अस्ति. Mudrana asti does not mean that one or two books have a printing mistake. What it means is that the original manuscript itself has a printing mistake or writing mistake and it got carried. So all the copies that are available today in the market will have this kind of typing mistake. कीदृशः मुद्रणदोषः? भाष्ये विद्यमानं किं वचनं? स्मरयति एनं वनगुल्म. Let's go to the previous slide. The bhashya sentence is स्मरयति एनं वनगुल्म. Instead of that, there is a typing mistake in Tattvabodhini and it says a smarayati enam vanagulma. Tatra Tattvabodhinya mudrana dosha asti smarayati enam vanagulma. Now this looks like a single matra difference. Instead of sma, it has become sma. But this is a kind of blunder because as soon as instead of smarayati you say smarayati, dhatu changes. So smarayati was smru adhyane. स्मारयति इज स्मृ चिंतायाम. अतः स्मरयति एनं वनगुल्म इत्यस्य स्थाने स्मारयति एनं वनगुल्म इति वदामश्चेत् इदं भाष्यवाक्यं स्मृचिन्तायाम् इति धातोः विषये अस्ति. अतः स्मृचिन्तायाम् इत्यस्य विषये अपि शुद्धकर्तुः कर्मसंज्ञा भवितुम् अर्हति इति अनुचितः निर्णयः अस्य अध्येतॄणां विषये भवितुम् अर्हति. If you read this sentence, then you will be misguided that the smarayati, which is smruchintayam, for that dhatu, the shuddha karta becomes karma. What is the reality? For the smarayati, shuddha karta becomes karma. But for smarayati, it remains in the karta. If you read this line incorrectly, you will get a completely different conclusion. Unfortunately, it is exactly what happened for the author of this book also. And in the old editions of Shuddhi Kaumudi, he took this sentence as pramana and tried to justify an incorrect siddhanta, which he has then rectified in your Bhasha Paka book, which he has also rectified it in the next version of Shuddhi Kaumudi. अतः एतत् सर्वम् अत्र लेखकेन स्पष्टरूपेण अस्मिन् पाठे निर्दिष्टमस्ति. शुद्धिकौमुद्यां तेन कीदृशः दोषः कृतः, कथं तादृशः दोषः कृतः इति चेत् तत्त्वबोधिन्यां विद्यमानः तादृशः दोषः तेन तादृशः एव प्रमाणरूपेण अग्रे स्वीकृतः अस्ति. तदनन्तरम् अन्येषां ग्रन्थानाम् अवलोकनानन्तरम् अयं तत्त्वबोधिन्यां विद्यमानः दोषः अस्ति इति ज्ञात्वा तस्य स्पष्टीकरणम् अत्र भाषापाकपुस्तके अपि दत्तं. शुद्धिकौमुद्याः अग्रे यत्किमपि मुद्रणं थर्ड एडिशन और फोर्थ एडिशन whichever the new edition came up, तत्रापि तादृशस्य दोषस्य निराकरणं कृतम्. So this is just for information. तत्र अस्माभिः एतादृशः दोषः न भूत्. अतः किं स्मर्तव्यमिति चेत् स्मारयति इत्यस्य प्रयोगे शुद्धकर्तुः तृतीया, तत्र स्मृचिन्तायाम् इति धातुः, स्मरयति इत्यस्य प्रयोगे शुद्धकर्तुः द्वितीया, तत्र कर्मत्वं भवति, तत्र स्मृ आध्याने इति धातुः. अनेन प्रकारेण अत्र एतयोः द्वयोः पाठयोः मिलित्वा स्मृ आध्याने तथा स्मृ चिन्तायाम् एतयोः द्वयोः धात्वोः निजन्तप्रयोगस्य विषये विवरणं कृतमस्ति. अत्रैव भवतां पुस्तके विद्यमानयोः एतयोः द्वयोः पाठयोः नवपञ्चाशदधिकशततमस्य षष्ट्यधिकशततमस्य च पाठस्य अध्ययनं समाप्तम्. भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 90-अधिकशततमः पाठः घट इति धातोः विषये णिच् प्रत्ययस्य कथं विधानं भवति तस्मिन् विषये नियमान् प्रतिपादयति. पुनरेकवारं तत्र धातुपाठे पश्यामः. धातुपाठे घट इति त्रयः धातवः. घटचेष्टायाम् इति भौवादिकः, घटसङ्घाते घटभाषायाम् इति द्वौ धातु चौरादिकौ. अनेन प्रकारेण धातुपाठे घट इति त्रयः धातवः, भौवादिकः एकः, चौरादिकौ द्वौ. आदौ भौवादिकस्य विषये किञ्चित् जानीमः. भौवादिकः इत्युक्ते भ्वादिगणः घटचेष्टायाम् इति धातुः आत्मनेपदी घटते बिकम्स सिद्ध्यति इति तत्र अर्थः. घटते इति तत्र रूपं भवति.
घट इति धातुः घटादिगणस्य प्रथमः धातुः। सो घटादयः मितः इति गणसूत्रमेव घटधातोः आधारेण निर्मितम्। अतः धातुपाठे विद्यमानेन घटादयः मितः इति सूत्रेण घटादिगणे विद्यमानः प्रथमः धातुः घट अस्य धातोः विषये मित्वं भवति। अतः मितां ह्रस्वः इत्यनेन प्रक्रियायाम् उपधारस्वः। अतः घट प्लस नीच इत्यत्र आदौ अतोपधायः इत्यनेन वृद्ध्यादेशः घाटी इति स्थिते ततः मितां ह्रस्वः इत्यनेन उपधारस्वः। Let me repeat this once again. I also explained it in the previous class. Ata upadhayaha and mitam hraswaha are not anywhere related by utsarga apavada or anything. They are not even doing same or opposite actions. Ata upadhayaha is causing vruddhi, which is different than dirgha. So ata upadhaya has a different function. Mitam hraswa is causing hraswa. So आदौ वृद्ध्यादेशे कृते तदनन्तरं घाटी इति स्थिते तदनन्तरं मितां ह्रस्व इत्यनेन उपधारस्वः भवति। येन घटी इति आतिदेशिकधातुः सिद्ध्यति। अस्य रूपाणि घटयति घटयते एतादृशानि भवन्ति। वेळिसंहारे तस्य उदाहरणमस्ति, गरुडपुराणे तस्य उदाहरणमस्ति। अत्र क्रुधा सन्धिं भीमो विघटयति यूयं घटयत, नो चेत् विष्णुरथदण्डकोऽसौ विघटयति। अनेन प्रकारेण अस्य घट इति धातोः प्रयोगः अत्र कृतः दृश्यते। चुरादिगणे विद्यमानौ द्वौ धातु घटसंघाते घटभाषायाम् एतौ धातौ उभयपदिनौ एतयोः विषये घटादयः मितः इति सूत्रं न प्रवर्तते। सो घट भ्वादिगणे यः धातुः तस्यैव विषये घटादयः मितः। In fact, घटादयः मितः सूत्रम is in the भ्वादिगण. So gana sutras are also classified into ganas. So ghatadayah mitaha is in the bhwadigana, which essentially means that all the dhatus or certain subset of dhatus of bhwadigana are included over there. अतः चुरादिगणस्य घटसंगाते घटभाषायाम् इत्येतयोः घटादिगणे ग्रहणं न भवति। एतौ धातौ मितौ न स्वीक्रियते। अतः एतेषां णिजन्तप्रक्रियायाम् अतोपधायाः इत्यनेन दीर्घादेशे कृते टाइपिंग मिस्टेक। अतः एतयोः णिजन्तप्रक्रियायाम् अतोपधायः इत्यनेन वृद्ध्यादेशे कृते घाटी इत्येव सिद्ध्यति। पुनः तत्र उपधारस्वः न प्रवर्तते। अतः अत्र घाटयति घाटयते इति रूपाणि। अतः किं स्मर्तव्यं? भ्वादिगणे विद्यमानस्य घटधातोः घटयति इति रूपं, चुरादिगणे विद्यमानयोः घट इति उभयोः अपि धात्वोः घाटयति इति रूपं। बहूनि उदाहरणानि तत्र पुस्तके दत्तानि सन्ति। कमलवनोद्घाटनं कुर्वते ये, प्रविघाटयिता, द्यूतसभाद्यपकारस्थानोद्घाटन, उद्घाटको and so on. So multiple examples have been given. अनेन प्रकारेण अत्र अस्मिन् पाठे त्रयाणां घट इति धातूनां चिन्तनं कृत्वा एकस्य विषये मित्वम् उक्त्वा तत्र घटयति इति रूपम्, अपरयोः द्वयोः विषये मित्वं नास्ति अतः घाटयति इति रूपम् इत्येव विषयः अत्र ज्ञापितः अस्ति। अत्र अन्यः कोऽपि विशेषः न वर्तते। अत्रैव भवतां पुस्तके विद्यमानस्य 90-अधिकशततमस्य पाठस्य अध्ययनं समाप्तम्। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 63-अधिकशततमः पाठः भी बिभेति इत्यस्मात् धातोः णिच् प्रत्ययः कथं भवति इत्यस्मिन् विषये किञ्चित् प्रतिपादयति। तत्र भी इति जुहोत्यादिगणस्य तृतीयगणस्य धातुः बिभेति इति रूपं। भी इति धातोः णिजन्ते आहत्य 4 रूपाणि भवन्ति। अंडरस्टैंड दिस पॉइंट वेरी केयरफुली। भापयते, भीषयते, भाययते and भाययति। अतः किम किम अत्र दृश्यते? In one case there is a pugagama, in one case there is a shugagama, and in other case there is no agama. So it is simply bhayayate. If you have a shugagama it is bhishayate, and if you have a pugagama it is bhapayate. यत्र आगमः भवति तत्र केवलम् आत्मनेपदस्यैव रूपं भवति। यत्र आगमः न भवति तत्र परस्मैपदस्य अपि रूपम् आत्मनेपदस्य अपि रूपम्।
अतः भापयते भीषयते इति केवलम् आत्मनेपदे एव प्रयोगः। भापयति इति अशुद्धं रूपं, भीषयति इति अशुद्धं रूपं, भाययते इत्यत्र तु उभयथा भाययते भाययति इति रूपं भवितुम् अर्हति। इदानीम् एतेषां चतुर्णां रूपाणां प्रक्रिया अस्माभिः द्रष्टव्या। प्रत्येकस्मिन् विषये कः सन्दर्भः अस्ति, कः अर्थः तत्र अस्ति, एतत् सर्वं ज्ञेयं। परन्तु तस्मात् पूर्वम् एतेषां सर्वेषां वाक्ये कथं प्रयोगः भवति तत् पश्यामः। तत्र भी धातुः अकर्मकः अस्ति, रामः बिभेति इत्येव तत्र प्रयोगः। यस्मात् भीतिः तस्य पंचमी विभक्तिः, रामः सिंहात् बिभेति, अतः तत्र कर्मपदं न विद्यते। अतः भी धातुः अकर्मकः, अतः गतिबुद्धि प्रत्यवसानार्थ शब्द कर्म अकर्मकाणाम् अणिकर्तासणो इति सूत्रेण शुद्धकर्तुः ण्यन्त प्रयोगे कर्मसंज्ञा भवितुमर्हति। अतः पुत्रः बिभेति इति शुद्धधातोः प्रयोगः। पिता पुत्रम्, अत्र पुत्रम् इति शुद्धकर्तुः कर्मसंज्ञा भवति, अतः पुत्रम् इति द्वितीयया तत्र प्रयोगः कृतः दृश्यते। One of the four verbs you can use, पिता पुत्रं भापयते भीषयते भाययते भाययति इति सर्वम्। इदानीं भापयते भीषयते भाययते तथा भाययति एतानि चत्वारि रूपाणि सन्ति इति अस्माभिः दृष्टम्। तत्र एतेषां चतुर्णामपि रूपाणाम् अर्थे कश्चन सूक्ष्मः भेदः विद्यते, तस्मिन् विषये इदानीं जानीमः। तत्र भी धातोः धात्वर्थस्य विषये किञ्चित् सूक्ष्मचिन्तनं करणीयम्। अंडरस्टैंड दिस पॉइंट। तत्र व्याख्यानेषु भी धातोः इत्युक्ते भयस्य मूलं प्रयोजनं किम् इत्यस्मिन् विषये चर्चा कृता अस्ति। So if you take these two sentences, say a child is afraid of lion versus a child is afraid of father. So on a top level, there is a basic difference between two statements is what the Vyakhyanas are going to explain. Yatra vayam vadamaha शिशोः नो चेत् बालकस्य भीतिः सिंहात् अस्ति, तत्र actual bhiti is from the lion. So it's not like a specific object that the lion is holding or anything. The lion itself is the reason why the kid is afraid. Whereas in the second case, when we say the father is the reason why the child is afraid, most typically, and you have to understand it on a bigger level, most typically the kid is afraid of the father not because of father as a whole, but because maybe he's angry, he's hitting him, he's shouting at him, something like that, he has a rod in his hand, and so on. When the same father is going to play with him, feed him an ice cream or something, the fear is going to go away. So tatra bhitihi kasmat udbhavati, the actual object is the origin of fear, or some kind of situation is the origin of the fear. एतस्मिन् विषये तत्र किञ्चित् चिन्तनं कृतमस्ति। यत्र भयस्य मूलं करणे विद्यते, some kind of instrument or some kind of situation is causing a fear. Like for example, a stick in father's hand generates the fear in the kid. So साक्षात् प्रयोजककर्तुः कारणात् भयं नास्ति, परन्तु तत्र प्रयोजककर्त्रा प्रयुक्तं साधनं भीतिं जनयति। तत्र when the fear originates not from the original karta but from some object, some situation, some instrument present with the karta, tatra bhayayati and bhayayate, these two forms should be used. Tatra bhi dhatoho bhayayati bhayayate ete dve रूपे प्रयोक्तव्ये। किम उदाहरणं? पिता पुत्रं dandena, the kid is afraid because of a rod in father's hands, so pita putram dandena भाययति इति वदामः। नो चेत् भाययते इति अपि वक्तुं शक्यते, उभयथा प्रयोगः साधुत्वं प्राप्नोति। अनेनैव प्रकारेण वनरक्षकः सिंहं, the lion is typically not afraid of the forest officer, but if the forest officer has say a stick having say fire on it,
He is afraid of that fire. So Vanarakshakaha Siham Agnina Bhayayate Tatra Bhayasya Moolam Kartari Nasti Apitu Karne Asti Ataha Atra Bhayayati Nochet Bhayayate Iti Prayogadvayam Siddhyati Atra Prakriya Sarala Asti Bhitatoho Nich Pratyay Krute Achoniti Iti Vruddhihi Bhai plus E Echo Yavayavaha Iti Aya Adeshaha भायी सनाद्यन्ता धातवः इति धातुसंज्ञा णिचश्च इति सूत्रेण उभयपदं भवति भायी प्लस शप प्लस ती और ते भाययति भाययते इति सिद्ध्यति द प्रक्रिया इज एक्सट्रीमली सिंपल अग्रे गच्छामः यत्र नाउ द सेकंड केस यत्र भयस्य मूलं साक्षात् प्रयोजककर्तरि अस्ति the kid is afraid of the lion even if the lion brings him a chocolate the thing that he is the lion makes the kid afraid of him so bhayasya moolam sakshat prayojakakर्तरि अस्ति साक्षात् प्रयोजककर्ता भीतिं जनयति तस्य समीपे विद्यमानं वस्तु भीतिं न जनयति तत्र हेतु भयम् अस्ति हेतुकर्ता मीन्स प्रयोजककर्ता रिमेंबर द प्रीवियस क्लास हेतुकर्तुः जायमानं भयं तत् हेतुभयम् तस्य विषये the remaining two verbs bhishayate and bhapayate. Let's go to the previous slide. These remaining two words bhishayate and bhapayate. So yatra bhayasya moolam prayojakakartari asti तत्र भीषयते भापयते इति द्वे रूपे प्रयोक्तव्ये राक्षसः मुनीन् भीषयते. So the munis are afraid of the rakshasa by the virtue of the fact that they are rakshasa. Sihaha mrugan bhapayate. The deers, animals are inherently afraid of the lion. Sihaha mrugan bhapayate. Rakshasaha munin bhishayate. उभयत्र केवलम् आत्मनेपदमेव भवति भीषयति भापयति इति अशुद्धौ प्रयोगौ स्तः. अत्र कथं प्रक्रिया भवति इति चेत् this prakriya bit is a little complex but it is there in your book so let's take a quick look at it. हेतु भयस्य विषये see this is the हेतु भय हेतु भयस्य विषये बिभेतेर् हेतु भये इत्यनेन भी धातोः विकल्पेन आकारादेशः भवति. So that's the first step. You can either have bhi or that becomes bha. So tatra bibheter hetu bhaye iti sutrena bhi dhatoh vikalpena akaradeshah bhavati. So that's the first step. So you start with bhi and optionally now you get bhi and bha. Next step akaradeshasya pakshe pugagamah bhavati. अर्तिर्हीव्ली रीक्नु यीक्ष्मा यातां पुङ्णौ इति सूत्रेण यत्र पूर्वम आकारादेशः क्रियते तत्र पुगागमः भवति. So earlier you had bhi or bha. That bhi is going to remain as it is. There will be no pugagama. The bha will have a pugagama. So you will get bha plus puk plus nica bhapi iti bhavati. Akaradeshasya abhava pakshe. So when the standalone bhi was there, bhiyo hetu bhaye shuka iti sutrena shugagamah bhavati. So if you do akaradesha, you will do a pugagama. If you do not do akaradesha, you will do a shugagama. And that akaradesha itself is optional. So you have both the pathways possible. You start with bhi, optionally do akaradesha. If you do akaradesha, you do pugagama. So you get bhapayate. If you do not do akaradesha, then you do a shugagama. So it will be bhi and shukka. So भीषी इति आतिदेशिक धातुः भीषयते इति रूपम्. अत्र उभयपक्षे भीस्म्योर् हेतुभये इति आत्मनेपद प्रकरणे विद्यमानेन सूत्रेण केवलम् आत्मनेपदस्यैव प्रत्ययः. अतः भापयते भीषयते इति अत्र रूपे सिद्ध्यतः. सिद्धान्तकौमुद्यामपि एतत् स्पष्टीकृतम् अस्ति. ण्यन्ताभ्याम् आभ्याम् आत्मनेपदं स्यात् हेतोः चेदिदं भयस्मयो. This abhyam talks about two dhatus, bhi and smi. The sutram itself has two dhatus, bhi and smi. Nyantabhyam abhyam. So this sutra talks about both the dhatus. Atmane padam syad
हेतोः चेत्, if it is hetu bhaya, हेतोः चेत्, सो मुण्डो भापयते, मुण्डो भीषयते इति अत्र कौमुद्याम् उदाहरणानि दत्तानि। अनेन प्रकारेण एकः एव भी धातुः तस्य चत्वारि रूपाणि, भाययति भाययते इति रूपद्वयं तदा प्रयुज्यते यदा भयस्य मूलं कर्णे विद्यते, यथा वनरक्षकः सिंहम् अग्निना भाययते। अपि च भीषयते भापयते इति रूपं तदा प्रयुज्यते यदा भयस्य मूलं साक्षात् प्रयोजककर्तरि अस्ति, यथा राक्षसः मुनीन् भीषयते, सिंहः मृगान् भापयते। अनेन प्रकारेण अत्र अस्मिन् पाठे भी धातोः चत्वारि निजन्तरूपाणि, तेषाम् अर्थेषु विद्यमानः भेदः स्पष्टीकृतः अस्ति। अत्रैव भवतां पुस्तके विद्यमानस्य 63-शततमस्य पाठस्य अध्ययनं समाप्तम्। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 91-शततमः पाठः ज्वल इति धातोः णिच् प्रत्ययः कथं भवति इत्यस्मिन् विषये किञ्चित् प्रतिपादयति। तत्र धातुपाठे ज्वलदीप्तौ इति धातुद्वयं विद्यते। Now if you see, both of them are identical. ज्वलदीप्तौ भादि परस्मैपदी अकर्मकसे, ज्वलदीप्तौ भादि परस्मैपदी अकर्मकसे, अत्र धातुद्वयम् उक्तमस्ति। सेम थिंग वी सॉ अर्लियर आल्सो, स्मृ इत्यस्य विषये धातुद्वयम् आसीत्, अत्रापि ज्वल इत्यस्य विषये धातुद्वयम् अस्ति। अत्र किमर्थं धातुद्वयम् इति चेत् वस्तुतः तु अयम् एकः एव धातुः, एकः एव धातुः धातुपाठे द्विवारं पाठितः अस्ति। किमर्थम् इति चेत् तत्र द्वौ गणौ स्तः, प्रत्येकस्मिन् गणे अस्य धातोः निर्देशः इष्यते। So dhatu patha has two ganas. If you go to the dhatu patha and if you open these antar ganas, you will see there are so many ganas. There is one gana called ghatadi gana and there is another gana called jwaladi gana. This jwala dhatu, we want it to be part of jwaladi gana and we also want it to be part of ghatadi gana. So then for simplicity what they do is they just replicate the same dhatu. Saha eva dhatuः dhatu pathe द्विवारं पाठितः अस्ति। तत्र एकः पाठः घटादित्वार्थः, अपरः पाठः ज्वलादित्वार्थः। घटादिगणे धातोः किं प्रयोजनं? घटादयः मितः इत्यनेन तत्र मित्वं विधीयते। ज्वलादिगणे किं प्रयोजनं? ज्वलिति कसन्तेभ्यो णः इति सूत्रेण तत्र ण इति कश्चन कृत् प्रत्ययः भवति। So different ganas have different prayojana. The prayojana of jwaladi gana is that words present in the jwaladi gana get a certain krut pratyaya called na. अतः तत्र सिद्धांत कौमुद्यां किं स्पष्टीक्रियते? ण प्रत्ययार्थं पठिष्यमाणः। ज्वल इति धातु वस्तुतः ण प्रत्ययार्थं ज्वलादिगणे भवेत्, परन्तु मित्वम् अपि तस्य इष्यते, अतः घटादिगणे तस्य पुनरावर्तनं कृतमस्ति। ण प्रत्ययार्थं पठिष्यमाणः एव अयं, मित्वार्थम् अनूद्यते, गेट्स रिपीटेड, गेट्स कॉपीड इति अर्थः। अतः घटादिगणे यः ज्वल इति धातुः निर्देशः अस्ति, तस्य आधारेण तस्य सामर्थ्यात् ज्वल इति धातुः मित् स्वीक्रियते। ण्यन्त प्रक्रियायां मितां ह्रस्वः इत्यनेन ह्रस्वादेशे कृते प्रज्वलयति इति रूपं भवति। अंडरस्टैंड दिस, बोथ द धातुस् हैव प्रज्वलयति इति रूपम्. It is because these are not different dhatus at all. Is the same dhatu. In Ghatadigana, it defines the Upadhar Raswa because of Mitva, so we get Jwalayati, so it is replicated at the other place. Is the same dhatu, it's not two identical dhatus, it's the same dhatu that is being copied across two places. Ataha Ghatadigane Patha Samarthyat Atra Mitta इति स्वीक्रियते। ण्यन्त प्रक्रियायां मितां ह्रस्वः इति ह्रस्वादेशे कृते देवदत्तः दीपं प्रज्वलयति इति रूपं सिद्ध्यति। परन्तु यत्र ज्वल इति धातुः उपसर्गं विना प्रयुज्यते,
When you use the Jwala Dhatu without Upasarga, Tatra Anyadekam Ganasutram Asti. So if we go to the list of all the Ganasutras, you will see Ghatadayah Mitaha as the main Ganasutra. Tadanantaram Agre Kimasti Jwala Bhala Mhala Namam Anupasargad Va. इत्युक्ते ज्वल इति धातुः उपसर्गं विना प्रयुज्यते चेत् मित्वं विकल्प्यते ज्वल वल मल नमाम् अनुपसर्गात् वा विकल्पेन मित्वं भवति अतः केवलः ज्वल धातुः उपसर्गं विना प्रयुक्तः ज्वल धातुः तस्य विषये मित्वं विकल्प्यते अतः उपधारस्वः अपि विकल्प्यते मित्वं भवति चेदुपधारस्वः भवति मित्वं न भवति चेदुपधारस्वः न भवति अतः देवदत्तः दीपं ज्वलयति देवदत्तः दीपं ज्वालयति इति उभयथा साधुत्वं प्राप्नोति अतः सोपसर्गस्य विषये तु केवलं प्रज्वलयति इति रूपम् उपसर्गं विना प्रयुक्तः अस्ति चेत् ज्वलयति ज्वालयति इति रूपम् तर्हि one very well known prayoga then creates a problem prajwalito jnanamayah pradeepah prajwalito jnanamayah pradeepah ityatra jwalita so you have an upadha dirgha which means that this cannot be mitta but there is a pra upasarga over there so upasargasya upasthitau tu mitvam nityam asti prajwalayati ityeva rupam bhavet अतः प्रज्वलितः ज्ञानमयः प्रदीपः इति प्रयोगः करणीयः तर्हि प्रज्वालितः ज्ञानमयः प्रदीपः इति साधुत्वम् इत्यस्य साधुत्वं कथं स्वीकर्तव्यम् इति चेत् तत्र सिद्धान्तकौमुद्यां किमुच्यते कथं तर्हि प्रज्वालयति उन्नामयति इति घयन्तात् तत्करोति इति णौ So see the cryptic language, but you should be able to understand this kind of language when you learn more and more detailed commentaries. So ghayanta tatkaroti iti nau. Kimuchyate tena tatra. So he says this is not a simple nijanta at all. He says first you take the jwala dhatu, add a ghay pratyaya, which is a krut samyaka pratyaya, and create a jwala as the word. सो तत्र घय इति प्रत्ययः क्रियते चेत् अत उपधायः इत्यनेन तत्र अवश्यम् उपधा दीर्घः भवति सो मिताम्रस्वः इज ऑल अबाउट ण्यन्त प्रक्रिया इट्स नॉट एवरीवेयर सो मिताम्रस्वः इज ओनली लिमिटेड टू द ण्यन्त प्रक्रिया अतः भय भावे घय प्रत्ययः ज्वल धातोः क्रियते सो प्रज्वल प्लस घय तत्र प्रज्वाल इति रूपं सिद्ध्यति इदानीं प्रज्वाल इति प्रातिपदिकं सर्वेभ्यः प्रातिपदिकेभ्यः तत्करोति तदाचष्टे इति णिच् प्रत्ययः भवति णिच् प्रत्यये कृते इष्ठवद् भावः भवति डोंट फॉरगेट व्हाट वी हैव लर्न्ड अ फ्यू क्लासेस अगो अतः अत्र प्रज्वालं करोति इत्यत्र प्रज्वाल प्लस णिच् इति णिच् प्रत्ययः प्रातिपदिकात् धात्वर्थे बहुलमिष्ठवच्च इति इष्ठवद् भावः प्रज्वाली इति तत्र आतिदेशिकधातुः सिद्ध्यति सो प्रज्वाल प्लस णिच् you get prajwali टिलोपः भवति इष्ठवद्भावः प्रज्वाली इति रूपम् अष्टवद्भावः भवति टिलोपे कृते तस्य स्थानिवद्भावात् उपधारस्वः न प्रवर्तते so टिलोप is not an alvidhi t need not be a single letter so स्थानिवदादेशो नल्विधौ इति तत्र स्थानिवद्भावः स्थानिवद्भावात् उपधारस्वः न प्रवर्तते अतः अत्र प्रज्वालयति इति रूपं सिद्ध्यति अनेन प्रकारेण स्थितस्य गतिः चिन्तनीया इति न्यायम् अनुसृत्य प्रज्वालयति इत्यस्य समर्थनार्थं see how grammarians also have to think on the face of it looks like an incorrect form परन्तु तत्र कथञ्चित् समाधेयं कथञ्चित् समाधानं कर्तव्यम् अतः आदौ घञ् प्रत्यये कृते unless you have all the pratyayas all the prakriyas all the derivations running in the brain it is not possible to quickly come up with a solution like this so घयन्तात् ज्वाल इति सिद्ध्यति प्रज्वाल इति वा सिद्ध्यति तत्र णिच् प्रत्यये कृते प्रज्वाली तत्र अग्रे प्रज्वालयति इति रूपम् अनेन प्रकारेण अत्र अस्मिन् पाठे प्रज्वालितो ज्ञानमयः प्रदीपः इत्यस्य साधुत्वं ज्ञापितम् अस्ति अत्रैव भवतां पुस्तके विद्यमानस्य 91-तमस्य पाठस्य अध्ययनं समाप्तम्
भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 92-शततमः पाठः श्रम इति धातोः विषये णिच् प्रत्ययः कथं विधीयते इत्यस्मिन् विषये किञ्चित् ज्ञापयति। तत्र श्रम तपसि खेदे च इति दिवादिगणस्य धातुः फोर्थ गण, श्रम इति दैवादिकः, अयम् अमन्तः धातुः अस्ति, अम् इति तस्य अन्ते अस्ति। सो रिमेम्बर दिस गणसूत्रम वी सॉ लास्ट टाइम, जनि जृष घ्नसु रञ्ज अमन्ताश्च। यत्र धातोः अन्ते अम् इति अस्ति तत्र तस्य मित्वं स्वीक्रियते। अतः अस्य अमन्तत्वात् जनिजृष् इति सूत्रेण इति गणसूत्रेण अस्य मित्वं स्वीक्रियते। अत्र ण्यन्त प्रक्रियायां मितां ह्रस्वः इत्यनेन ह्रस्वादेशः भवति। अतः तत्र श्रमयति विश्रमयति इति एव इत्युक्ते ह्रस्वघटितः एव प्रयोगः साधुः, विश्रामयति इति प्रयोगः साधुत्वं न प्राप्नोति। परन्तु विश्रामयति इति प्रयोगः साहित्ये दृश्यते, अतः तस्य साधुत्वस्य विषये किञ्चित् चिन्तनं करणीयम् इति अत्र कश्चन प्रश्नः, कश्चन आशयः अस्ति। Now we can actually employ the same trick that we saw in the previous lesson. So tatra kim asti, ज्वलयति इति रूपं प्राप्तं, प्रज्वलयति. We wanted prajwalayati, so we did this trick of adding a ghai pratyaya and then doing a णिच् and then ishtavad bhava. So here also विश्रमयति इति रूपं प्राप्तं, विश्रामयति इति रूपम् इष्यते, तर्हि किं कुर्मः, श्रम इति धातोः घञ् प्रत्यये कृते विश्राम इति रूपं निर्माय तत्र इष्टवद्भावे णिच् प्रत्यये विश्रामयति इति भवितुम् अर्हति. Only if V plus Shrama plus Ghaya would become Vishrama. So V plus Shrama plus Ghaya ityatra यदि विश्राम इति रूपं स्यात् तर्हि तत्करोति तदा चष्टे इति णिच् प्रत्ययं कृत्वा विश्रामी इति आदिदेशिक धातु अवश्यं सिद्ध्येत्. So just like what we did for Jwala, we can repeat it for Vishrama. When the Ghai pratyanta form becomes Vishrama, in the previous case, the Ghai pratyanta form actually had an Upadha Dirgha because of Atupadhayaha, and we got Prajwala, so we could finally create Prajwalayati by णिच् and Ishtavad Bhava. So here also, if we get Vishrama, the life would be easy. But श्रम धातोः घञ् प्रत्ययान्त रूपं विश्रामः इति नास्ति, अपितु विश्रमः इत्येव अस्ति. तत्र अत उपधायाः इति सूत्रेण उपधादीर्घे प्राप्ते नोदात्तोपदेशस्य मान्तस्य अनाचमेः इति सूत्रेण तत्र उपधादीर्घः निषिध्यते. अतः तत्र श्रमः नो चेत् विश्रमः इत्येव रूपे साधुत्वं प्राप्नुतः. इत्युक्ते किं, वि प्लस श्रम नो चेत् श्रम इत्यस्य ण्यन्तरूपं किं, श्रमयति और विश्रमयति. तस्यैव घयन्तं रूपं किं, विश्रमः नो चेत् श्रमः. अतः विश्रामयति नो चेत् विश्रामः इति उपधा दीर्घः प्रयोगः यत्र दृश्यते तादृशानां शब्दानां साधुत्वज्ञापनं क्लेशाय. तो तत्र साहित्ये बहुत्र विश्रामयति विश्रामः एतादृशानि रूपाणि प्रयुक्तानि दृश्यन्ते. तत्र व्याख्यातृभिः मल्लिनाथ and others, they have explicitly told that this is अपाणिनीय प्रयोग. अतः तत्र व्याख्यातृभिः तस्य अपाणिनीयत्वं प्रतिपादितमस्ति. उत्तररामचरिते विश्रामो हृदयस्य यत्र जरसा यस्मिन्नहार्यो रसः इति प्रयोगः दृश्यते. So Veeraraghav, the Tikakar over there, explicitly says Vishramah iti apaniyam. किं कारणं, नोदात्तोपदेशस्य मान्तस्य अनाचमे इति वृद्धेः प्रतिषेधः. परन्तु हर्षेण विश्रामः विश्रमः इति उभयोः साधुत्वम् उक्तमस्ति. So Dvirupa kosha, the kosha that gives two similar forms, similar looking forms, तत्र विश्राम विश्रम इति उभयथा दत्तमस्ति.
अतः हर्षस्य mateन उभयथा साधुत्वम् अस्ति। विश्रामं लभतां ददं च शिथिलज्जाबन्धमस्मद्धनुः इत्यत्र विश्रामम् इति अपाणिनीयः पाठः, तत्र विश्रान्तिम् इति भवेत्. So Raghava Bhatta, who has written the Tika on Abhijnana Shakuntalam, tells us to replace the word Vishrama by Vishranti. So tatra apaniniyah patha iti tasya matam. Atha yantaramaadishya dhuryan vishramaya iti saha. Many of you might have studied this in the Raghuvamsha. तत्रापि मल्लिनाथेन विश्रामय इति अपपाठ नो चेत् अपाणिनीय प्रयोग विश्रमय इति ह्रस्वपाठः अस्ति इति किञ्चित् उक्तमस्ति. So basically people are taking safe stand and they are saying that these are apaniniya prayogas, but some of them have been, or some other people have justified them, like Harsha for example has ended up in justifying them. वैयाकरणेषु अपि अस्मिन् विषये मतभेदाः विद्यन्ते. केचन वैयाकरणाः अस्य साधुत्वं स्वीकुर्वन्ति, केचन वैयाकरणाः वदन्ति अयम् असाधु एव. तस्मिन् विषये अत्र केचन विषयाः पुस्तके प्रतिपादिताः सन्ति. माधवीय धातुवृत्तौ उच्यते कथं सूर्यविश्रामभुः एवमादिकं प्रयोगम् अन्यायमेव. So these are not correct is what he says. दुर्घटवृत्तौ शरणदेवेन अस्य साधुत्वं ज्ञापितमस्ति. So he says अनाचमिकमीनाम् इति वक्तव्यम्. So नो धातोपदेशस्य मान्तस्य अनाचमेः तत्र एकं वार्तिकं विद्यते अनाचमिकमीनाम् इति वक्तव्यम्. तत्र श्रमिममीनाम् इति वक्तव्यम् इति अपि केचन जनाः पठन्ति इति मैत्रेयरक्षितस्य मतं तेन तत्र उद्धृतमस्ति. So some dhatus are to be excluded from that nishedha. No dhatopadeshasya mantasya anachamehe. This is the nishedha of vruddhi. Some dhatus have to be ignored, excluded from the nishedha. Shrama, vama, etadrishaha dhatavaha tatra naiva svikartavyaha. नो चेत् तत्र कश्चन अन्यः चुरादिगणस्य धातुः अस्ति. श्रम, निकेत, कुण, गुण इति चुरादिगणे धातूनाम् आवली विद्यते. तत्र श्रम इति कश्चन धातुः अस्ति, तस्य विश्राम इति रूपम्. So that shrama dhatu you don't consider it as mita and then you say vishrama iti kathanchit tatra samadhanam dattamasti. The funny thing is Bhattoji Dikshita in Siddhanta Kaumudi takes both sides. So this is very uncommon of Bhattoji Dikshita. स्फुरति स्फुलत्योर घई इत्यस्मिन् सूत्रे सः वदति विश्राम इति अपाणिनीयम्. So technically he is not saying it is wrong. He is only saying it is apaniniyam. And then later on mitam hraswa ityasmin sutre sah kim vadati? Mitam hraswaha 6492 ityasmin sutre पूर्वस्मात् सूत्रात् वा चित्त विरागे इत्यस्मात् सूत्रात् वा इति स्वीक्रियते. तस्य व्यवस्थित विभाषा रूपेण ग्रहणं क्रियते. व्यवस्थित विभाषा means sometimes only that vibhasha is to be used, not always. So it's not a typical option or a typical vibhasha. व्यवस्थां ज्ञापयितुं तत्र विभाषा स्वीक्रियते. अतः तत्र मितां ह्रस्वः इति सूत्रे वाचित्त विरागे इत्यस्मात् वा इति अनुवर्त्य व्यवस्थित विभाषाश्रयणात् अस्य सिद्धिः इति वृत्तिकारस्य मतम्. So he is taking the silent stand or neutral stand over here. He just says it is apaniniyam and he says vrittikara means kashikakara has justified this and therefore vishramaya, vishramayan and so on prayogas are acceptable. So Balamanorama expands on this vrittikrut iti भाष्ये न एतदृश्यते अतः अत्र वृत्तिकारस्य मतम् इति स्पष्टरूपेण उक्तमस्ति. तत्त्वबोधिन्याम् अपि अयमेव विषयः. व्यवस्थितविभाषा इत्यस्य कः अर्थः इति चेत् क्वचित् ह्रस्वः न प्रवर्तते. Something like bahulam. So क्वचित् ह्रस्वः न प्रवर्तते इति भावः. And then he gives a very beautiful alternate explanation. He says केचित्तु घयन्तात् क्रमशब्दात् प्रज्ञाद्यनिक्रामशब्दं स्वीकृत्य तस्मात् तत्करोतीति नौ संक्रामयतीति. So he says what some people do is that they first do the ghai pratyaya. The ghai pratyaya will give you the krama and then there is a sutram called prajnadibhyah anaha. Prajnadibhyascha iti sutram asti. Tadhita prakarane vidyamana idam sutram asti. प्रज्ञादिगणस्य शब्देभ्यः स्वार्थे अण इति प्रत्ययः विधीयते. इत्युक्ते you can just add अण प्रत्यय without changing any kind of meaning.
सो अत्र अस्य शब्दस्य श्रम इति शब्दस्य प्रज्ञादिगणे ग्रहणं कृत्वा तत्र स्वार्थे अण् प्रत्ययस्य प्रयोगं कृत्वा इदानीं श्राम इति शब्दः नो चेत् क्रम इत्यस्य क्राम. He gives the example of krama. Same thing can be repeated for shrama also. So shrama ityasya shrama iti parivartanam krutva tadanantaram once you have shrama you can go with tat karoti tadacha shtrenich prayoga just like what we saw in the jwala case. So anena prakarena atra kathanchit vishramayati iti tatvabodhinyam spashटीकृतमस्ति. अनेन प्रकारेण अत्र वैयाकरणेषु अपि मतभेदाः दृश्यन्ते. केचन वैयाकरणाः एतत् अनुचितम् इति वदन्ति, केचन वैयाकरणाः अत्र अपाणिनीयत्वं स्वीकृत्य तथापि साधुत्वम् अस्ति इति प्रतिपादयन्ति. अनेन प्रकारेण अत्र अस्मिन् पाठे श्रमधातोः णिच् प्रत्यये कृते वस्तुतस्तु श्रमयति इति रूपं, परन्तु कथञ्चित् श्रामयति इत्यस्यापि साधुत्वं वक्तुं शक्यम् इति सर्वः विषयः वर्णितः, स्पष्टीकृतः, निर्दिष्टः, उक्तः, पाठितः, चर्चितः वर्तते. अत्रैव भवतां पुस्तके विद्यमानस्य 92-तमस्य पाठस्य अध्ययनं समाप्तम्. भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 93-तमः पाठः ज्ञा इति धातोः विषये णिच् प्रत्ययः कथं भवति तस्मिन् विषये प्रतिपादयति. तत्र ज्ञा इति वस्तुतः धातुद्वयं विद्यते. So you see 3 धातुस् over there, but hold on to that for now. तत्र ज्ञा अवबोधने इति अस्ति 9th गण जानाति जानीतः जानन्ति. ज्ञा नियोगे इति अस्ति 10th गणे अपि धातुः अस्ति. अतः अत्र धातुपाठे ज्ञा इत्याख्यौ द्वौ धातु क्रियादिगणे विद्यमानः ज्ञा अवबोधने टु नो इत्यस्मिन् अर्थे प्रयुज्यते. जानाति जानीतः जानन्ति इति रूपाणि. चुरादिगणे ज्ञा नियोगे टु ऑर्डर. सो टिपिकली आंग उपसर्गेण सह प्रयुज्यते. आज्ञापयति आज्ञापयतः इति रूपाणि भवन्ति. अतः ज्ञा नियोगे आकारान्तः धातुः अस्ति, अतः अर्ति ह्री इत्यनेन सूत्रेण पुगागमः ज्ञापयति इति रूपं भवति. अत्र तु जानाति जानीतः जानन्ति इत्येव रूपाणि. We have not entered the Nijanta territory. The Churadigana is anyway Churadigana, so it gets Sunicha. But for Kryadigana, it's normal Janati, Janita, Jananti. Now, in this Churadigana, if you go a little below, you also see a different similar looking dhatu called Jnapa. So, Jna is different, but this is Jnapa. So, Atra Churadigane, Jnapa, Jnane, Jnapane. So to know or to demonstrate इति कश्चन अन्यः धातुः विद्यते. तत्रैव विद्यमानेन ज्ञपादयः मितः इति गणसूत्रेण अयं धातुः मित् स्वीक्रियते. सो तत्र चुरादिगणे अपि ज्ञपादयः मितः इति गणसूत्रमस्ति. तेन गणसूत्रेण ज्ञपादीनां धातूनां मित्त्वं स्वीक्रियते. So this ज्ञप धातु is mit, so you get ज्ञपयति form with the rasva. So understand, ज्ञा नियोगे इत्यस्य भवति ज्ञापयति, ज्ञप इत्यस्य भवति ज्ञपयति. धातुस् themselves are different. ज्ञपयति इत्यत्र ज्ञप धातुः, ज्ञापयति इत्यत्र ज्ञा धातुः. अस्य धातोः विषये कश्चन अन्यः अपि विषयः अस्ति. वस्तुतः अत्र मया धातुपाठे लिखितमस्ति ज्ञप ज्ञाने ज्ञापने च. This is for our understanding. But in the original dhatu patha that you see in book, for example, तत्र केवलं ज्ञप मित् च इति निर्देशः दृश्यते. इत्युक्ते तत्र ज्ञप धातोः अर्थः एव उक्तः नास्ति. In the typical traditional books that you see, you do not see the meaning of the dhatu jnapa. You only see jnapa mitcha. सिद्धांत कौमुद्यामपि ज्ञप मिच्छ इति अस्य निर्देशः अस्ति, परन्तु तदनन्तरम् अयं ज्ञाने वर्तते, अयं ज्ञापने वर्तते इति निर्देशः कृतः लभ्यते. कथं तद् बालमनोरमायां स्पष्टीकृतमस्ति. प्रच्छज्ञीप्सायाम् इत्यत्र ज्ञीप्सा इति शब्दः ज्ञप धातोः सिद्ध्यति.
श्लाघहुं स्थाशपां दीप्स्यमानः इति सूत्रे अपि दीप्सा इति शब्दः नो चेत् दीप्स्यमान इति शब्दः ज्ञपधातोः सिद्ध्यति। प्रच्छदीप्सायाम् इत्यत्र ज्ञाने इति ज्ञपधातोः प्रयोगः। श्लाघुं स्थाशपां नीप्स्यमानः अत्र ज्ञापने इति ज्ञपधातोः प्रयोगः। अनेन प्रकारेण ज्ञाने नो चेत् ज्ञापने इति प्रयोगदर्शनेन अस्य धातोः ज्ञानं ज्ञापनम् इति अर्थद्वयं स्वीक्रियते इति आशयः। इदानीं तत्र धातुपाठे वस्तुतः आदौ अपि कश्चन एकः धातुः निर्दिष्टः आसीत्। ज्ञामारणतोषणनिशामनेषु इति कश्चन तत्र धातुः निर्दिष्टः आसीत्। तत्र इत्युक्ते ज्ञामारणतोषणनिशामनेषु इति धातुः पृथक् धातुः नास्ति, अपि तु क्र्यादिगणे विद्यमानस्य ज्ञा अवबोधने इत्यस्यैव मित्वार्थं पुनः पाठः। Just like the way earlier Jwala dhatu was repeated purely for making it mita, in the same way the Jna dhatu, which is actually in the ninth gana, janati, janitah, jananti, that has been repeated as Jna marana toshana nishamaneshu in bhwadi gana purely to make it mita. कस्मिन् अर्थे? मारणम् इत्यस्मिन् अर्थे, तोषणम् इत्यस्मिन् अर्थे, निशामनम् इत्यस्मिन् अर्थे. So in these three meanings, so basically in the Kriyadi Gana, the Jna dhatu is used typically in the meaning of to know, janati iti arthah. परन्तु धातूनाम् अनेक अर्थाः सन्ति, अतः अस्यैव धातोः मारणम् इति अर्थः, तोषणम् इति अन्यः अर्थः, निशामनम्, I will come to each of these, इति अन्यः अर्थः, एतेषु सर्वेषु अपि अर्थेषु अयं धातुः मित् स्वीक्रियते। तद् दर्शयितुम् अस्य धातोः भ्वादिगणे घटादिगणे पुनः ग्रहणं कृतमस्ति। मारणे इत्युक्ते किं? टु किल, पशुं ज्ञपयति और संज्ञपयति. So ज्ञा धातु when used in the sense of killing, you use upadhar haswa, pashum samjnapayati, in the nijanta form. This does not affect the normal forms. Janati will be the normal form, but in the nijanta form it will be upadhar haswa. Toshana, to please, to satisfy, to make happy. Harim jnapayati. Nishamana, to indicate, to give guidance. Rupam jnapayati. तत्र माधवीय धातु वृत्तौ निशामने इत्युक्ते दर्शयति इत्यपि अर्थः दर्शितः अस्ति। तत्रापि रूपं दर्शयति इत्यस्य स्थाने रूपं ज्ञापयति इति वक्तुं शक्यते। पदमञ्जर्यां निशामनम् इत्यस्य स्थाने निशानम् इति शब्दः दृश्यते। सो पदमञ्जर्यां तत्र निशामनम् इत्यस्य स्थाने निशानं तीक्ष्णीकरणम् इति निर्देशः दृश्यते। शरं ज्ञापयति, शरं तीक्ष्णीकरोति इति प्रयोगः। इदानीं तत्र निशामनम् इत्यस्मिन् अर्थे उपधारह्रस्वे कृते ज्ञापयति इति रूपं सिद्ध्यति। सो बोधयति इत्यस्मिन् अर्थे ज्ञापयति इति रूपं सिद्ध्यति, परन्तु अवबोधनार्थे कुत्रचित्, I will fix this, कुत्रचित् ज्ञापयति इति अपि रूपं दृश्यते। सो वस्तुतः निशामनम् इत्यनेन ज्ञापयति इति रूपं भवेत्, परन्तु अवबोधनार्थे ज्ञापयति इति रूपं दृश्यते। तस्य त्रिभिः प्रकारैः समाधानं कृतमस्ति। चौरादिकस्य ज्ञा नियोगे इत्यस्य धातोः इदं रूपं, धातूनाम् अनेकार्थाः सम्भवन्ति, अतः चौरादिकस्य ज्ञा धातोः तत्र ज्ञापयति इति प्रयोगः अवबोधनार्थे अपि भवितुमर्हति इति एकं समाधानं। मारणतोषणनिशामनेषु इत्यत्र निशामन इत्यस्य अवबोधनम् इति अर्थः एव नास्ति. सो निशामन, if you don't take the avabodhana as the artha, then whole problem is solved. So निशामन इत्यस्य अर्थः बोधनम् इति नास्ति, केवलं सींग, चाक्षुषज्ञानम् इत्येव अस्ति। अतः तस्मिन्नेव अर्थे उपधारस्वः, अन्यत्र मित्वं न भवति, अतः उपधारस्वः अपि न भवति इति द्वितीयं समाधानं। नो चेत् पदमञ्जर्यां निशामनम् इत्यस्य स्थाने निशानम् इति प्रयोगः दृश्यते. So anyway he does not accept the form of nishamanam, and therefore there is no question of upadharasva. So padamanjarikarasya matena tatra
बोधनार्थे मित्वं नैव प्रवर्तते अतः अवश्यमेव दीर्घः भवति। अनेन प्रकारेण अत्र अन्ते निशामनम् इत्यस्य विषये बोधनार्थे यद्यपि उपधा ह्रस्वः भवितुम् अर्हति तथापि ज्ञापयति इति शब्दस्य कथं साधुत्वं तस्य त्रयः उपायाः निर्दिष्टाः वर्तन्ते। अगेन दिस इज स्थितस्य गतिः चिन्तनीया। अस्माभिः अपि ज्ञापयति इत्यस्यैव शब्दस्य अवबोधनार्थे बहुवारं प्रयोगः क्रियते, तस्य एतादृशं समाधानम् अत्र दत्तमस्ति। अनेन प्रकारेण अत्र भवतां पुस्तके विद्यमानस्य 93-शततमस्य पाठस्य अध्ययनं समाप्तं, किञ्च अत्र णिजन्तप्रकरणस्य अपि अध्ययनं समाप्तम्। Okay, so there are two questions. Both of them are kindly out of scope, but let me answer, quickly tackle both of them. What is, the first question is, what is Ishtavad Bhava? This is explained a few classes ago. I spent a significant amount of time explaining what is Ishtavad Bhava. So you have to go back and listen to the previous classes. But Ishtavad Bhava is basically the Prakriya behaves as if there is an Ishthan Pratyaya. So in Tadhita Prakaranam, when I taught Ishthan Pratyaya, I also taught Ishtavad Bhava. इष्ठन् प्रत्ययः नास्ति, निच् प्रत्ययः अस्ति, तथापि इष्ठन् प्रत्यय सदृशी प्रक्रिया भवति, that is called इष्ठवत् भाव. So in इष्ठन् प्रत्यय there will be a tilopa. So when niche pratyaya happens, again there will be a tilopa. So that's called Ishtavad Bhava. Now there is another question. Can you please explain what is tilopa? T samnya achontyadi T iti sutram. So starting from the last swara up to everything else is called T. So that T is removed. So when you say Shrama plus Nicha, the T part, which is essentially the last that gets removed. So you have Shram plus E and then it becomes Shram. So T lopa means removal of an entity called T. What is T? The last swara and all the Vyanjanas. So now there is no Vyanjana after the last swara. So just the last swara will be called T. That will be removed.